पार्थाय प्रतिबोधितां भगवता नारायणेन स्वयं व्यासेन ग्रथितां पुराणमुनिना मध्ये महाभारतम् अद्वैतामृतवर्षिणी भगवती नमोऽस्तु ते व्यासविशालबुद्धे सर्वं जगदव्यक्तमूर्तिना मत्सानि सर्वभूतानि न चाहं तेषवस्थितः न च मत्सानि भूतानि पश्य मे योगमैश्वरम् भूतभृन्न च भूतर्वभूतानि कौन्तेय प्रकृतिं यान्ति मामिकां कल्पक्षये पुनस्तानि कल्पादौ विसृजाम्यहम् प्रकृतिं समवष्टभ्य विसृजामि पुनः पुनः भूतग्रहं तेषु कर्मसु मया दक्षेण प्रकृतिः सुविहिंसिताः महात्मानस्तु मां पार्थ दैवी प्रकृतिमाश्रिताः भजन्त्यनन्यमनसो ज्ञात्वा बोधादिमव्ययम् सततं जय भगवद्गीते जय भगवद्गीते हरिः कमलविहारिणि हरिः कमलविहारिणि सुन्दर सुकुमारिणि